श्री कुलदेव्यै नमः। ओम श्री गणाधिपतये नमः। ओम श्री गुरुभ्यो नमः। ओम श्री महाकाल्यै नमः। ओम श्री महालक्ष्म्यै नमः। ओम श्री महासरस्वत्यै नमः। ओम दुं दुर्गायै नमः। ओम श्री गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलसारभक्षितं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजं। गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। ओम श्री मां काली मां लक्ष्मी महासरस्वती स्वरूपिणी। ओम दुं दुर्गायै नमः। ओम अपसर्पन्तु ते भूते भूत भुवि संस्थिता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया। ओम अपसर्पन्तु ते भूते भूत भुवि संस्थिता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया। ओम अपसर्पन्तु ते भूतये भूत भुवि संस्थिता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया। ओम वेदनामपि वेदाय देवानां देवतात्मने चम्यं कल्पयामि शुद्धानां शुद्धिहेतुवे। ओम परब्रह्मणे नमः। अचमनीयं समर्पयामि। प्रणवस्य परब्रह्म ऋषि परमात्म देवता दैवी गायत्री छन्दः प्राणायाम विनियोगः। ओम भू ओम भुव ओम स्व ओम ओम जन ओम तपा ओम सत्यम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम्। अस्माकं सर्वेषां सकुटुम्बानां क्षेमस्थैर्यायुरारोग्यैश्वर्यक्षे स्थिरलक्ष्मी कीर्तिलाभं शत्रुपराजय पुत्र पौत्रादि वृद्ध्यर्थं समस्त मंगल प्राप्त्यर्थं सर्वापत्शान्ति पूर्वक समस्त पीड परिहारार्थं मम श्री जगदम्बा प्रसादेन सर्वाभीष्ट फलव्याप्ति धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्धि द्वारा श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुं दुर्गा देवता प्रीत्यर्थं कल्पोक्त विधानेन यथाशक्ति श्री देवी पूजां करिष्ये। ओम ओंकार रूपाय नमः। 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 ओम दुं दुर्गायै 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 नमः। कलशस्य मुखे रुद्रकण्ठे विष्णुसमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणस्मृतां कुक्षौ तु सागराः सर्वे सप्तद्वीपे वसुन्धरः। ऋग्वेदोऽथ यजुर्वेदः सामवेदो अथर्वणः अङ्गैश्च सहिता सर्वे कलशन्तु समाश्रितः। गायत्री चैव सावित्री शान्ति पुष्टिकरी तथा अयान्तु यजमानस्य धूर्तक्षयकारकः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु। ओम पवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरे देव देवेश सवाभ्यन्तरं शुचिः। तदादौ निर्विघ्नेन परिसमाप्तिद्वारम् उत्तरोत्तर वृद्ध्यर्थं श्री महागणपति पूजां करिष्ये। ओम श्री गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलसारभक्षितं उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजम्। ओम श्री महागणाधिपतये नमः। ध्यानं ध्यायामि। ओम श्री महागणाधिपतये नमः। अवाहनं अवाहयामि। ओम श्री महागणाधिपतये नमः। शुद्धोदकस्नानं स्नापयामि। ओम श्री महागणाधिपतये नमः। भस्मं धारयामि। ओम श्री महागणाधिपतये नमः। हरिद्रां समर्पयामि। ओम श्री महागणाधिपतये नमः। कुंकुमं समर्पयामि। ओम श्री महागणाधिपतये नमः। अक्षतान् समर्पयामि। ओम श्री महागणाधिपतये नमः। बिल्वपत्र पुष्पं समर्पयामि। ओम श्री महागणाधिपतये नमः। धूपम् अग्रापयामि। ओम श्री महागणाधिपतये नमः। कर्पूरदीपं दर्शयामि। ओम श्री महागणाधिपतये नमः। घण्टानादं श्रावयामि। ओम श्री महागणाधिपतये नमः। नैवेद्यं निवेदयामि। नैवेद्यं विशिष्टार्घ्यं समर्पयामि। ओम श्री महागणाधिपतये नमः। ताम्बूलं समर्पयामि। ओम श्री महागणाधिपतये नमः। दक्षिणां समर्पयामि। ओम श्री महागणाधिपतये नमः। प्रार्थनं साष्टांग नमस्कारं समर्पयामि। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। मंत्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपं यत्पूजितं महादेव परिपूर्णं तदस्तु मे। अनया पूजया भगवान सर्वात्मक श्री महागणाधिपति सुप्रीतः सुप्रसन्नः वरदो भवतु। तदादौ निर्विघ्नेन परिसमाप्तिद्वारं उत्तरोत्तर वृद्ध्यर्थं ओम श्री कुलदेवी पूजां करिष्ये। ओम श्री कुलदेवी नमः। ध्यानं ध्यायामि। ओम श्री कुलदेवी नमः। अवाहनं अवाहयामि। ओम श्री कुलदेवी नमः। शुद्धोदक स्नानं स्नापयामि। ओम श्री कुलदेवी नमः। भस्मं समर्पयामि। ओम श्री कुलदेवी नमः। हरिद्रां धारयामि। ओम श्री कुलदेवी नमः। कुंकुमं धारयामि। ओम श्री कुलदेवी नमः। अक्षतां समर्पयामि। ओम श्री कुलदेवी नमः। बिल्वपत्र पुष्पं समर्पयामि। ओम श्री कुलदेवी नमः। धूपम् अग्रापयामि। ओम श्री कुलदेवी नमः। कर्पूरदीपं दर्शयामि। ओम श्री कुलदेवी नमः। घण्टानादं श्रावयामि। ओम श्री कुलदेवी नमः। नैवेद्यं निवेदयामि। नैवेद्यं विशिष्टार्घ्यं समर्पयामि। ओम श्री कुलदेवी नमः। ताम्बूलं समर्पयामि। ओम श्री कुलदेवी नमः। दक्षिणां समर्पयामि। ओम श्री कुलदेवी नमः। प्रार्थना नमस्कारं समर्पयामि। ओम श्री कुलदेवी सुप्रीतः सुप्रसन्नः वरदो भवतु। ओम अतः शुभतिथौ ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गा देवता पूजा पारायणं करिष्ये। अस्माकं सर्वेषां सह कुटुंबानां क्षेम स्थैर्यायुरारोग्य ऐश्वर्य स्थिरलक्ष्मी कीर्तिलाभ शत्रुपराजयं पुत्र पौत्रादि अभिवृद्ध्यर्थं समस्त मंगल प्राप्त्यर्थं सर्व आपत् शांति पूर्वकं समस्त पीड परिहारार्थं मम श्री दुर्गा देवता प्रसादेन सर्वाभीष्ट फलप्राप्ति धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्धि द्वारा श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गा देवता प्रीत्यर्थं कल्पोक्त विधानेन यथाशक्ति पूजा पारायणं करिष्ये। ओम भूव ओम सुवः ओम मह ओम जनः ओम तपः ओम सत्यम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम्। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। या रक्तांबुजवासिनी विलासिनी चंडांशु तेजस्विनी या रक्तरुधिरं भारा हरि सखी या श्रीमनोल्लाधिनी या रत्नाकर मंदनाथ प्रकथितः वैष्णवस्वय गेहिनी सामां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। सरसिजनयने सरोजहस्ते धवळाधरं शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरि प्रसीदम्यहम्। ओम श्री देवी नमः ध्यायामि। परमानंद बोधाब्दौ निमग्न निजमूर्तये सांगोपांगमिदं स्नानं कल्पयामि प्रसीद मे। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः शुद्धोदक स्नानं स्नापयामि। अनादि शाश्वतं शांतं चैतन्यं चित्स्वरूपकं चिदंगं वृषभाकारं चिद्भस्मलिंगधारणं। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः भस्मं धारयामि। श्रीखंडं चंदनं दिव्यं गंधाढ्यं सुमनोरम क्षेपणं सुरश्रेष्ठ चंदनं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी गंधं धारयामि। हरिद्रा स्वर्णवर्णवा सर्व सौभाग्यदायिनी सर्वालंकारं क्यायिं देवी त्वं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः हरिद्रां समर्पयामि। हरिद्राचूर्ण संयुक्तं कुंकुम कामदायकं वस्त्रालंकारणं सर्वं देवी त्वं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः कुंकुमं समर्पयामि। अक्षतान् दगलान् दिव्यास्तिलतण्डुलमिश्रितान् अर्पयामि महाभक्त्या प्रसीद परमेश्वरे। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः अक्षतान् समर्पयामि। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिआयुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः बिल्वपत्रं समर्पयामि। शेवंतिका बकुल चंपक पाटलाब्जाय पन्नागजाजिकरवीर साल पुष्पै बिल्व प्रवाला सुशमी दल मालिकाभित्वं पूजयामि जगदीश्वरी प्रसीद। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः पुष्पं समर्पयामि। वनस्पतिरसोपेतो गन्धाढ्यो धूप उत्तमम् अग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः धूपं समर्पयामि। कर्पूरगौरं करुणावतारं संसारपारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः कर्पूरदीपं दर्शयामि। गमनार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घण्टारवं भक्त्या सर्वोपद्रवनाशनम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः घण्टानादं श्रावयामि। नैवेद्यं षड्रसोपेतं नानाभक्ष्यं समन्वितं दधि क्षीरं घृतोपेतं नैवेद्यं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः नैवेद्यं निवेदयामि। नैवेद्यं तविशिष्ट अर्घ्यं समर्पयामि। भोगीफलं समायुक्तं नागवल्लीदलैर्युक्तं कर्पूरचूर्णं संयुक्तं ताम्बूलं प्रतिगृह्यताम्। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः ताम्बूलं समर्पयामि। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसं अनंत पुण्यफलदं प्रयच्छामि महेश्वरी। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः दक्षिणां समर्पयामि। प्रकृष्ट पापनाशाय प्रकृष्ट फलसिद्धये प्रदक्षिणं करोमि ईश परमेश्वरे। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः प्रदक्षिणं समर्पयामि। नमः सर्वितार्थाय जगदाधार हेतवे साष्टांगोऽयं प्रणामस्ते दीनत्वेन मया कृतः। ओम श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी ओम दुम दुर्गायै नमः। साष्टांग नमस्कारं करोमि। ॐ यज्ञेन यज्ञमयजन्त देवस्थानि धर्माणि प्रथमान्यासन्तेन कमयमानः स चन्त यत्र पूर्वे साध्या सन्ति देवः। ॐ श्री मा काली मा लक्ष्मी महासरस्वती स्वरूपिणी। ॐ दुं दुर्गायै नमः। मंत्र पुष्पांजलि समर्पयामि। ॐ नमः चण्डिकायै नमः। अस्माकं सर्वेषां सकुटुम्बानां क्षेमस्थैर्यं आयुरारोग्य ऐश्वर्य स्थिरलक्ष्मी कीर्तिलाभ शत्रुपराजयं पुत्रपौत्रादि अभिवृद्ध्यर्थं समस्त मंगलप्राप्त्यर्थं सर्वापत्शान्तिपूर्वक समस्त पीडपरिहारार्थं मम श्री जगदम्बा प्रसादेन सर्वाभीष्ट फलप्राप्ति धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्धि द्वार श्री मां काली मां लक्ष्मी महासरस्वती स्वरूपिणी। ओम दुं दुर्गायै नमः। दुर्गा देवता प्रीत्यर्थं श्री देवी मूर्ति रहस्य पाठं करिष्ये। मूर्ति रहस्यम। ओम नंदा भगवती नाम या भविष्यति नंदजास्तुत सा पूजिता भक्त्या वशी कुर्याज जगत्त्रयां कनकोत्तम कांतिः सा सुकांति कनकांबरा देवी कनकवर्णभा कनकोत्तम भूषणं कमलांकुश पाशाब्जैर अलंकृत चतुर्भुज इंदिरा कमला लक्ष्मीः सा श्री रुक्मांबुजासना या रक्तदंतिका नाम देवी प्रोक्ता मया नघ तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहम्। रक्तांबरा रक्तवर्ण रक्त सर्वांग भूषणं रक्तायुध रक्तनेत्र रक्तकेशाति भीषणं रक्ततीक्ष्ण नख रक्तदशना रक्तदंतिके पतिं नारी वानो रक्ता देवी भक्तं भवेज्जनम्। वसुदेव विशालसा सुमेरु युगलस्तने दीर्घौ लंबावती स्थूलौ तावतीव मनोहरौ कर्कशावती कान्तौ तौ सर्वानन्दपयोनिधि भक्तां सम्पायये देवी सर्वकामदुघौ स्तनौ खड्गं पात्रं च मुसलं लाङ्गुलं च बिभ्रती सा आख्यात रक्तचामुण्डा देवी योगीश्वरीति च अनया व्याप्तम् अखिलं जगत्सावर जंगमम् इमां यः पूजयेद् भक्त्या स व्याप्नोति चराचरम्। अधीतेय इमं नित्यं रक्तदन्त्या वपुः स्तवं तं सा परिचरेद् देवी पतिं प्रियमेवाङ्गना शाकांबरी नीलवर्णा नीलोत्पला विलोचन गंभीरनाभस्त्रिवली विभूषित तनूधरी सुकर्कश समोत्तुंग वृत्तपीन घनस्तने मुष्टिं शिलीमुखां पूर्ण कमला कमलालय पुष्पपल्लव मूलादि फलाढ्यं शाक संचयं काम्यानन्तरसैर्युक्तं क्षुत्तृन्मृत्युभयापहं कार्मुकं च स्फुरत् कान्ति बिभ्रति परमेश्वरी शाकंबरी शताक्षी सा सैव दुर्गा प्रकीर्तितम्। विशोका दुष्टदमनी शमनी दुरितापदम् उमा गौरी सती चंडिकां सा च पार्वती शाकंबरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् नमन् अक्षयम् अश्नुते शीघ्रमन्नपानामृतं फलम्। भीमापि नीलवर्ण सा दंष्ट्रादशनभासुर विशाललोचना नारी वृत्तपीन पयोधरम् चंद्रासं च डमरूं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदास्तुतं। तेजोमंडल दुर्दश भ्रामरी चित्रक्रांति भृत चित्रानुलेपना देवी चित्रावरण भूषिते चित्रभ्रमरपाणिः सा महामारीति गीयते। इत्येता मूर्तयो देव्यायाः ख्याता वसुधाधिपम् जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनून् नमः। इदं रहस्यं परमं न वाच्यं कस्याचित् त्वयं व्याख्यान दिव्यमूर्तीनामभीष्टफलदायकम्। तस्मात् सर्वप्रयत्नेन देवीं जपं निरन्तरं सप्तजन्मार्जितैर्घोरैर्ब्रह्म हत्यासमैरपि पाठमात्रेण मन्त्राणाम् उच्यते सर्व किल्बिषैः। देव्यां ध्यानं मया ख्यातं गुह्याद् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलं प्रदः। ಧ್ಯಾನಪೂರ್ಣಂ ಜ್ಞಾನಂ ಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ಧ್ಯಾನಪೂರ್ಣಂ ಜ್ಞಾನಂ ಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ಅನುದಿನ ಗುರುವಿಗೆ ಅನುರಾಗ ಭಕ್ತಿಯಲ್ಲಿ ಜನನ ಮರಣ ರಹಿತ ಜಂಗಮಗೆ ಬೆಳಗಿರಿ. ಜ್ಞಾನಪೂರ್ಣಂ ಜ್ಞಾನಂ ಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ನಾನೇನೆಂಬುದು ಬಿಡಿರಿ, ನರಕದ ಪ್ರಾಪ್ತಿ ಜ್ಞಾನಿಗಳೊಡನಾಡಿರಿ. ಹೀನ ವಿಷಯದ ಜನ್ಮ ಹಿಂದುಳಿಸಿ ಲಿಂಗಕ್ಕೆ ದೇವನಿಗತಿ ಎಂದು ಮನವಪ್ಪಿ ಬೆಳಗಿರಿ. ಜ್ಞಾನಪೂರ್ಣಂ ಜ್ಞಾನಂ ಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ಸ್ಥೂಲವು ಮಾನವ ಜನ್ಮ ಹುಟ್ಟಿ ಬರುವುದು ದುರ್ಲಭವು. ಕೊಟ್ಟಾನು ಶಿವನಿಗೆ ಮಾಡಿದ ಫಲದಿಂದ, ಕೊಟ್ಟಾನು ಗುರು ಯಮಗೆ ಬೇಡಿದ ಫಲದಿಂದ ಹುಟ್ಟಿದ ಮಗನೆಸರು ಶಿವನೆಂದು ಕರೆಯಿರಿ. ಜ್ಞಾನಪೂರ್ಣಂ ಜ್ಞಾನಂ ಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿ. ಓಂ ಶ್ರೀ ಓಂಕಾರ ರೂಪಿಣ್ಯೈ ನಮಃ. ಓಂ ಶ್ರೀ ಸರ್ವಮಂಗಲಾಯೈ ನಮಃ. ಓಂ ಶ್ರೀ ನಿತ್ಯ ಮುಕ್ತಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಪಾವನ ಪದಾಯೈ ನಮಃ. ಓಂ ಮಂಗಲಂ ನೀರಾಂಜನಂ ಸಮರ್ಪಯಾಮಿ. ಅಸ್ಮಿನ್ ಶುಭ ಮುಹೂರ್ತ ಮಮ ಕುಟುಂಬಸ್ಯ ಸರ್ವಾರಿಷ್ಟ ಪರಿಹಾರಾರ್ಥಂ ಸುಖ ಶಾಂತಿ ಸಮೃದ್ಧ್ಯರ್ಥಂ ಸ್ಮೃತಿ ಸ್ಮೃತ್ಯರ್ಥಂ ಫಲಂ ಪ್ರಾಪ್ತ್ಯರ್ಥಂ ಓಂ ಶ್ರೀ ಮಾ ಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮೀ ಮಹಾ ಸರಸ್ವತಿ ಸ್ವರೂಪಿಣಿ ಓಂ ದುಂ ದುರ್ಗಾಯೈ ನಮಃ. ದುರ್ಗಾ ದೇವತಾ ಪ್ರೀತ್ಯರ್ಥಂ ನಾರಿಕೇಳಫಲಂ ಸಮರ್ಪಯಾಮಿ. ಓಂ ನಮಃ ಈಶನ್ಯೈ ನಮಃ ಗಿರಿಜಾಯ ನಮಃ. ಓಂ ನಮಃ ಗಾಯತ್ರ್ಯೈ ನಮಃ. ಓಂ ನಮಃ ಮಹಾಲಕ್ಷ್ಮೈ ನಮಃ. ಓಂ ನಮಃ ಶಿವಾಯ ನಮಃ. ಓಂ ನಮಃ ದುರ್ಗಾಯ ನಮಃ. ಓಂ ನಮಃ ಮಹಾಕಾಳಿಯೈ ನಮಃ. ಓಂ ಮಹಾ ಸರಸ್ವತೈ ನಮಃ. ಓಂ ಶ್ರೀ ಕುಲದೇವಿಯೈ ನಮಃ. ಓಂ ನಮಃ ಪಾರ್ವತೈ ನಮಃ. ಓಂ ನಮೋ ನಮಃ ನಮಸ್ಕಾರಂ ಕರೋಮಿ. ಸರ್ವಮಂಗಳ ಮಂಗಲ್ಯೆ ಶಿವೆ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣ್ಯೆ ತ್ರ್ಯಂಬಕೆ ಗೌರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ. ಶರಣಾಗತ ದೀನಾರ್ಥ ಪರಿತ್ರಾಣ ಪರಾಯಣೆ ಸರ್ವರ್ಷಾರ್ಥೇ ದೇವಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ. ಸರ್ವಸ್ವರೂಪೇ ಸರ್ವೇಶೇ ಸರ್ವಶಕ್ತಿ ಸಮನ್ವಿತೆ ಭಯಭ್ಯಸ್ತ್ರಾಯಿನೋ ದೇವಿ ದುರ್ಗಾ ದೇವಿ ನಮೋಸ್ತುತೆ. ರೋಗಾನ್ ಶೇಷಾನ್ ಪಾಂಶಿ ತುಷ್ಟ ರೂಷ್ಟ ತುಕಾಮಾನ್ ಸಕಲಾನ್ ಅಭಿಷ್ಟಾನ್ ತ್ವಾಂ ಆಶ್ರಿತಾನಾಂ ನ ವಿಪನ್ನರಾಣಾಂ ತ್ವಾಂ ಆಶ್ರಿತಾಯ ಶ್ರೇತಾಂ ಪ್ರಯಾಂತೆ. ಸರ್ವಬಾಧಾ ಪ್ರಶಮನಂ ತ್ರೈಲೋಕ್ಯ ಶಾಖಿಲೇಶ್ವರೇ ಏವಮೇವ ತ್ವಯ ಕಾರ್ಯಮಸ್ಮದ್ವೈರಿ ವಿನಾಶನಂ. ಓಂ ಶ್ರೀ ಮಾ ಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮೀ ಮಹಾ ಸರಸ್ವತಿ ಸ್ವರೂಪಿಣಿ ಓಂ ದುಂ ದುರ್ಗಾಯೈ ನಮಃ. ಪ್ರಾರ್ಥನಂ ಸಮರ್ಪಯಾಮಿ. ದೀಕ್ಷಾನ್ವಿತೋ ನರೇಂದ್ರಶ್ಚ ಸ್ವಯಂ ಗುರು ಪುರೋಹಿತ ಬಿಲ್ವಪತ್ರಾರ್ಘ್ಯಮಂತ್ರೇಣ ದದ್ಯಾದೇವ ಸಮಂತ್ರಕಂ. ಸರ್ವಸ್ವರೂಪೇ ಸರ್ವೇಶೇ ಸರ್ವಶಕ್ತಿ ಸಮನ್ವಿತೆ ಬಿಲ್ವಾರ್ಘ್ಯಂಚ ಮಯಾ ದತ್ತಂ ದೇವಿ ಪ್ರತಿಗೃಹ್ಯತಾಂ. ಜ್ಞಾನೇಶ್ವರಿ ಗೃಹಾನ್ನಿಧ್ಯಂ ಸರ್ವಸೌಖ್ಯ ವಿವರ್ಧಿನಿ ಗೃಹಾನರ್ಘ್ಯಂ ಮಯಾ ದತ್ತಂ ದೇವಿ ವರದೋ ಭವ. ಓಂ ಶ್ರೀ ಮಾ ಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮೀ ಮಹಾ ಸರಸ್ವತಿ ಸ್ವರೂಪಿಣಿ ಓಂ ದುಂ ದುರ್ಗಾಯೈ ನಮಃ. ತರ್ಪಣಂ ತರ್ಪಯಾಮಿ. ಭಗವಾನಂ ನ ಜಾನಾಮಿ ನ ಜಾನಾಮಿ ವಿಸರ್ಜನಂ ಪೂಜಾಂ ಚೈವ ನ ಜಾನಾಮಿ ಕ್ಷಮಸ್ವ ಪರಮೇಶ್ವರಿ. यस्य स्मृत्यार्चना मुक्त्या तपः पूजां क्रियादुसोन्यूनं सम्पूर्णतां यते। सद्यो वन्दे सदाशिवं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरे। यत्कृतं तु महादेवी परिपूर्णं तदस्तु ते। अनेन तथा ज्ञानेन यत् विलितोपचारद्रवै कल्पोक्तविधिना कृत महाकाय महालक्ष्मी महासरस्वती स्वरूपिणी। ओम दुं दुर्गायै नमः। पूजनेन सुप्रीतः सुप्रसन्नः वरदो भवतु। ओम चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्री गुरुवे नमः। ओम शांति शांति शांति। सर्वे जना सुखिनो भवन्तु। समस्त सन्मंगलानि भवन्तु।